शेषः। सन्तान सम्पत्परिशुद्ध भक्ति विज्ञान वाग्देह सुपाटवादीन् दत्त्वा शरीरोत्थ समस्त दोषान् हत्वा स नो व्याद्गुरुराघवेन्द्रः। यत्पादोदक सञ्चयः सुरनदी मुख्यापगासादिता सङ्ख्यानुत्तम पुण्य सङ्घ विलसत् प्रख्यात पुण्यावहः। दुस्तापत्रयनाशनो भुवि महावन्ध्यासु पुत्रप्रदो व्यङ्गस्वङ्ग समृद्धिदो ग्रहवः पापापहस्तं श्रये। यत्पादकञ्जरजसा परिभूषिताङ्गा यत्पादपद्ममधुपायित मानसाये यत्पादपद्मपरिकीर्तन जीर्णवाचस्तद्दर्शनम् दुरितकानन।